विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वन्नारायणं देवमक्षरं परमं पदम् विश्वतः परमां नित्यं विश्वन्नारायणगो हरिं विश्वमेवेतं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायण परं ब्रह्म तत्त्वं नारायणः परः नारायणपरो ध्याता ध्यानं नारायणः परः यच्च किञ्चित् जगत्सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्तं विश्वशम्भुवम् पद्मकोशप्रतीकाशगुं हृदयं चाप्यधोमुखम् अधो निष्ट्यावितस्त्यां तेनाभ्यामुपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वाद्यर्विश्वतो मुखः सोऽग्रभुग्विभजन् तिष्ठन्नाहारजरः कविः त्रिविगोत्तमदस्यायी रश्मयस्तस्य सन्तता सत्तापयति स्त्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा अणीयोऽध्वाव्यवस्थितः नीलतो यदमध्यस्ताद्विद्युल्लेखेव भास्वरा नीवारशोकवत्तन्वी पीताभास्वत्यनोपमा तस्याः शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स हरिः सेन्द्रः सोऽक्षरः परमस्वराट् प्रथमं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् मूर्धरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो कृत्वा अत्यतिष्ठद्दशाङ्कुलं पुरुष एवेन पुंसम् यद्भूतयच्छोभ्यम् भूताप्रतत्त्वशेषानः यदन्नेनातिरोहति एतावानस्य महिमा अतो ज्यायागश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोत्थमुदयिर्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामत् शासनानशने अभि तस्मात् विराडजायत विराजोऽतिपूरुषः स जातोऽप्यनिच्यत पश्चाद्धोऽभिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमदन्वता स्कन्दोऽस्यास्तिराज्यम् ग्रीष्मशरद्धरिः सप्तास्यासन् परिधयः सप्तसमिधः कृताः देवाय यज्ञं दन्वानाः आज्ञन् पुरुषं वशं तैयज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवायजन्त साध्या ऋषयश्च ये तस्माद्यज्ञात् सर्वहुतः सम्भृशं बृहदाज्यं पशोगस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः रजः सामानि जज्ञिरे छन्दागंसि जज्ञिरे तस्मात् रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाभिहता निशाचरचमो रामाय तस्मै नमः रामान्नास्ति परायणं परतरं रामः सदा सोऽस्म्यहम् रामे चित्तलयः सदा भवतु मे
हो राम मामुद्धर श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने दाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो रामचन्द्रः प्रचोदयात्। बोले सियावर रामचंद्र की जय, हनुमान की जय। अभी भय प्रकटक वाला अवतार करेंगे, सभी लोग बैठ जाइए, थोड़ा भजन करेंगे, नृत्य सेवा इत्यादि, फिर उसके बाद में आगे कर गाने और बजाने वाले आगे जाएंगे सब लोग जोर शोर से जैसे है ना, सब लोग बहुत माइक्रोफोन है, सब लोग मिलके गाएं। हाँ फिनिश